मेधासूक्तम् ॐ श्रीगुरुभ्यो नमः हरिः ॐ ॐ मेधादेवीजुषमानन आगा आद्विश्वासि भद्रा सुमनस्य वाणा त्वया जुष्टा नुतमाना दुरुक्ता आन् द्विहत्वदेम वितते सुवीराः त्वया जुष्टऋषिर्भवति देवि त्वया ब्रह्मा गतश्रीरुतया आ त्वया जुष्टश्चित्रं विन्दते वसुषा नो जुजः सद्रविनो न मेधे मेधां म इन्द्रो दधातु देवी सरस्वती मेधां मे अश्विना मुभावादत्तां पुष्करस्रजा अप्सरासु जया मेधा गन्धर्वेषु जयन्मनः एं मेधा सरस्वती सामा आं मेधा सुरभिर्जुधदागु स्वाहा आमा आं मेधा सुरभिर्विश्वरूपा इरण्यवर्णा जगते जगम्या ऊर्जस्वते पयसा पिण्डमाणा सा मा आं मेधा सुरभिर्जुधताम् मयि मेधां मयि प्रजां मयि यज्ञस्तेजो दधातु मयिमेधां मयि प्रजां मयि इन्द्र इन्द्रयन्धधातु मयि मेधां मयि प्रजां मयि सूर्योभ्राजो ददातु ॐ हंसाय विद्महे परमहंसाय धीमहि तन्नो अंसप्रचोदयात् ॐ शान्तिः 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 शान्ति हरिः ॐ